ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। जुष्टोदमो न अतिथिर्दुरोणे इमन्नो यज्ञमुपयाहि विद्वान्। विश्वा अग्नेभियुजो विहत्य शत्रो यता मा भरा भोजनानि। अग्ने शर्धमहते सौभगाय तव द्युम्नान्युत्तमानि सन्तो। सञ्जास्पत्यगो सुयममागृणुष्व शत्रो यतामभितिष्ठा महागुंसि। अग्नेयो नोऽभितो जनः वृको वारो जिघागुंसति। तागस्त्वं वृत्रहञ्जहि वस्वस्मभ्यमाभर। अग्नेयो नोऽभिदासति समानो यश्च निष्ट्यः। इद्मस्येव प्रक्षायितः मातस्योच्छेष किञ्चन। त्वमिन्द्राभिभूरसि देवो विज्ञातवीर्यः। वृत्रः पुरुचेतनः अपप्राज इन्द्र विश्वागो अमित्रान्। अपापाचो अभिभूतेन जस्व अपोदीचो अपशूराधरा च ऊरौ। यथा तव शर्मन्मदेम तमिन्द्रं वाजयामसि। महे वृत्राय हन्तवे स वृषा वृषभो भुवत्। युजे रथं गवेषणगुं हरिभ्याम् उपब्रह्माणि जुजुषाणमस्थुः। विबाधिष्ठास्य रोदसी महित्वा इन्द्रो वृत्राण्यप्रतीतघन्वान्। हव्यवाहमभिमातिशाहम् रक्षोहणं पृतनासु जिष्णुम्। ज्योतिष्मन्तं दीद्यतं पुरन्धिम् अग्निज्ञस्यष्टकृतमाहुवेम। सृष्टमग्ने अभितत्प्रणाहि विश्वादेव पृतना अभिष्य। पुरन्नः पन्थां प्रतिशन् विभाहि ज्योतिष्मध्ये कजरन्न आयुः। त्वामग्ने हविष्मन्तः देवं मर्तास ईडते। मन्ये त्वा जातवेदसं सहव्यावक्ष्यानुषक्। विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नाभादुरिदादिपर्षि। अग्ने अत्रिवन्मनसाग्रणानः अस्माकं बोध्यविदातनूनाम्। पूषागा अन्वेतुनः पूषा रक्षत्पर्वतः पूषा वातगोसनोतुनः। पूषेमा आशा अनुवेद सर्वाः सो अस्माकम् अभयतमेन नेषत्। सुस्थिरा अघृणः सर्ववीरः अप्रयुच्छन् पुर एतु प्रजानन्। त्वमग्ने सप्रथा असि जुष्टो होतावरेण्यः त्वया यज्ञं वितन्वते। अग्ने रक्षागोंसि सेधति शुक्रशोचिरमर्त्यः पावक ईड्यः। अग्ने रक्षाणो अगोहसः प्रतिष्मदे वरीषतः तपिष्ठैरजरोदः। अग्ने हगुंसिन्यत्रिणम् दीद्यन्मर्त्येष्वा स्वेक्षयेषु च व्रता। आवातवाहि भेषजं विवातवाहि यद्रपः त्वगुं हि विश्वभेषजः। देवानां दूत ईयसे द्वाविमौ वातौ वातः आसिन्धोरापरावतः। दक्षं मे अन्य आवातु परान्यो वातु यद्रपः। यजतो वातते गृहे अमृतस्य निधिर्हितः। ततो नो देहि जीवसे ततो नो देहि भेषजं ततो नो मह आवह। वात आवातु भेषजं शम्भूर्मयो भूर्नो हृदे प्रण आयोगोषिदार्षत्। त्वमग्ने अयासि अयासन्मनसा हितः अयासनः व्यमोहिषे। अयानो देहि भेषजं दुष्टो अग्निराहुतः स्वाहा कृतः पिबर्तुनः स्वगा देवेभ्य इदं नमः। कामो भूतस्य भव्यस्य सम्राडे को विराजति स इदं प्रतिपप्पथे। वृतो नुत्सृजते वशी कामस्तदग्रे समवर्तताधि मनसो रेतः प्रसमयदासीत्। ततो बन्धुमसति निरविन्दन् हृदि प्रतीष्या कवयो मनीषा। त्वया मन्यो सरथमारुदन्तः हर्षमाणासो धृषतामरुत्वः। दिग्मेषव आयुधा सगोंशिशानाः उपप्रयन्ति नरो अग्निरूपाः। मन्युर्भगो मन्युरेवासुदेवः मन्युर्होता वरुणो विश्ववेदाः। मन्युं विष ईडते देवयन्तीः पाहि नो मन्यो तपसाश्रमेण। त्वमग्ने व्रतभृच्छुचिः देवागो आसादया इह। अग्ने हव्याय वोढवे व्रतानुबिभ्रद्व्रतपा अदाभ्यः। यजानो देवागो अदरः सुवीरः तथद्रत्नानि सुविदानो अग्ने। गोपायनो जीवसे जातवेदः चक्षुषो हेते मनसो हेते वाचो हेते ब्रह्मणो हेते। यो माघायुरभिदासति तमग्ने मेन्यामेनिं कृणु। यो मा चक्षुषा यो मनसा यो वाचा ब्रह्मणाघायुरभिदासति तयाग्ने त्वं मेन्या अमुमेनिं कृणु। यत्किञ्चासौ मनसा यच्च वाचा यज्ञैर्जुहोति यजुषा हविर्भिः तं मृत्युर्निरृत्या संविदानः। पुराधिष्ठादाहुतीरस्य हन्तु यातुधाना निरृतिरादुरक्षः। ते अस्य घ्नन्त्वनृतेन सत्यम् इन्द्रेषिता आद्यमस्य मत्सन्तो मा तत्समृद्धि यदसौ करोति। हन्मिदेहं कृतगुं हविः यो मे घोरमचीकृतः। अपाञ्चौत उभौ बाहू अपनह्याम्यास्यम्। अपनह्यामि ते बाहू अपनह्याम्यास्यम् अग्नेर्देवस्य ब्रह्मणा सर्वं ते वधुषं कृतं पुरामुष्य वषट्कारात् यज्ञं देवेषु नस्कृधि तुष्टमस्माकं भूयात् मास्मान् प्रापन्नरातयः अन्ति दूरे सतो अग्ने भ्रातृव्यस्याभिदासतः वषट्कारेण वज्रेण कृत्यागुं हन्मि कृतामहं यो मानक्तं दिवासायं प्रातश्चाह्नो निपीयते अद्यातमिन्द्रवज्रेण भ्रातृव्यं पादयामसि इन्द्रस्य गृहोऽसि तन्त्वा प्रपद्ये स गुस्साश्वः सह यन्मे अस्ति तेन ईडे अग्निं विपश्चितम् गिरा यज्ञस्य साधनं सृष्टीवानन्दितावानम् अग्ने शकेम ते वयं यमं देवस्य वादिनः अतिद्वेषागोऽसि तरेम अवतं मासमनसौ समोकसौ सचेतसौ सरेतसौ उभौ मामवतं जातवेदसौ शिवो भवतमद्यनः स्वयं कण्वानः स्वगमप्रयावं तिग्मशृङ्गो वृषभः शोचुचानः रत्नगोसधस्तमनुपश्यमानः आदन्तुमग्निर्दिव्यं ददान त्वन्नस्तन्तुरुतसेतुरग्ने त्वं पन्था भवसि देवयानः त्वयाग्ने पृष्ठं वयमारुहेम अथा देवैः सधमादं मदेम उदुत्तमं मुमुग्धिनः विपाशं मध्यमं चृत अबाधमानि जीवसे वयको सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो इन्द्राणे देवे सुभगा सुपत्नी उदघोषेण पतिविद्ये जिगाय त्रिघोषदस्यादघने योजनानि उपस्थ इन्द्रग्स्थविरं बिभर्ति सेनाः नाम पृथिवी धनञ्जया विश्वव्यता अदितिः सूर्यत्वक् इन्द्राणे देवी प्रासः ददाना सा नो देवी सुहवा शर्म यच्छतु आत्वाहार्षमन्तरभूः ध्रुवस्तिष्ठा विचातलिः विशस्त्वा सर्वा वाञ्छन्तु मा त्वद्राष्ट्रमधिभृशत् ध्रुवाद्यौर्ध्रुवा पृथिवी ध्रुवं विश्वमिदं जगत् ध्रुवाः पर्वता इमे ध्रुवो राजा विषामयम् इहैवैधिमा व्यधिष्ठाः पर्वत इवाविताचलिः इन्द्र इवेह ध्रुवस्तिष्ठ इह राष्ट्रमुधारय अभितिष्ठ व्रतन्यतः अधरे सन्तु शत्रवः इन्द्र इव वृत्रः तिष्ठ अपः क्षेत्राणि सन्तयन् इन्द्रेण मदीधरत् ध्रुवं ध्रुवेण हविषा तस्मै देवा अधिब्रवन् अयं च ब्रह्मणस्पतिः जुष्टेन रो ब्रह्मणावः पितॄणाम् अक्षमव्ययन्न किलार्षाथ यच्छक्वरेषु बृहतारवेण इन्द्रेषु ममदथाथा वसिष्ठाः पावकानः सरस्वती पादेभिर्वाजिनीवती यज्ञं वष्टुधियावसुः सरस्वत्यभिनोने शिवस्यः मापस्फरीः वयसा मान आधक् जुषस्व नः सख्या वेश्या च मा त्वत्क्षेत्राण्यरणानि गन्म वृञ्जे हविर्नमसा बर्हिरग्नौ अयामिस्रघृतवते सुवृत्तिः अम्यक्षिसत्मसदने पृथिव्याः अश्रायि यज्ञः सूर्येण चक्षुः इहार्वान्तमदिह्वये इन्द्रं जयित्रायते अस्माकमस्तु केवलः अर्वान्तमिन्द्रममुतो हवामहे योगो जिद्धनजिदश्वजिद्यः इमन्नो यज्ञं विहवे जुषस्व अस्य कुर्मो हरिवो मे दिनन्त्वा असंमृष्टो जायसे मातृवो श्रुतिः मन्द्रः कविरुतिष्ठो विवस्वतः घृतेन त्वा वर्धयन्नग्नाहुत धूमस्ते केतुरभवद्दिविश्रुतः अग्निरग्रे प्रथमो देवतानां संयातानामुत्तमो विष्णुरासीत् यजमानाय परिगृह्य देवान् दीक्षयेदगो हविरागच्छदन्नः अग्निश्च विष्णो तव उत्तमं महः दीक्षापालेभ्यो मनतगोहिषक्रा विश्वैर्देवैर्यज्ञैः संविधानौ दीक्षामस्मै यजमानाय धत्तं प्रतद्विष्णुस्तव ते वीर्याय मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषु त्रिषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वा नो मर्तोदयते स निष्यनियः विष्णव उर्गाया यदाशुत् प्रयः सत्रा मनसा यजाति एतावन्तन्नर्यमाभिवासात् विचक्रमे पृथिवीमेष एताम् क्षेत्राय विष्णुर्मनुषेदशस्यन् ध्रुवासो अस्य कीरयोजनासः कुरुक्षितिगो सुजनिमाचकार त्रिर्देवः पृथिवीमेष एताम् त्रिर्देवः पृथिवीमेष एताम् विचक्रमे शतर्च संहित्वा प्रविष्णुरस्तु तव सस्तवीयान् त्वेषगृह्यस्य स्थविरस्य नाम होतारं चित्ररथमध्वरस्य यज्ञस्य केतुगोरुषन्तम् प्रत्यर्थिं देवस्य देवस्य मह्ना श्रियात्वक्तिमतिथिञ्जनानाम् आनो विश्वाभिरोतिभिः सजोषाः ब्रह्मजुषाणो हर्यश्रयाहि वरे व्रजत्स्थविरेभिः सुषिप्रा। अस्मे च तद्वृषणगो शुष्ममिन्द्र इन्द्रस्तु वर्षा जनयन्नहानि जिगायोषिग्भिः पृतना अभिश्रीः प्रारोचयन्मनवे केतुमह्ना अविन्दज्योतिर्बृहतेरणाय अश्विनापवसे निह्वयेवाम् आनो नीयातगो सुकृताय विप्रा प्रातर्युक्तेन सुव्रतारथेन उपागच्छतमवसागतन्नः अभिष्टन्धीष्वश्विना न आसो प्रजावद्रेतो अह्रयन्नो अस्तु आवान्तोकेतन एतूतु जानाः सुरत्नासो देववीतिङ्गवेम त्वगोसामक्रतुभिः सुक्रतुर्भूः त्वं दक्षैः सुदक्षो विश्ववेदाः त्वं वृषा वृषत्वेभिर्महित्वा द्युम्नेभिर्द्युम्न्यभवो नृचक्षाः अषाढैयुत्सपृतनासुपप्रिम् सुवर्षामप्स्वां वृजनस्य गोपां भरेषु डागो सुक्षितिगो सुश्रवसं जयन्तं त्वामनुमदेम सोम भवामित्रो न सेव्यो घृतासुतिः विभूतद्युम्न एव या उसप्रथाः अथा ते विष्णो विदुषा चिदृत्यः स्तोमो यज्ञस्य राध्यो हविष्मतः यः पूर्व्याय वेधसे न वीयसे सुमज्जानये विष्णवे ददाशति यो जातमस्य महतो महिब्रवात् से दुष्टवाभिर्युज्यन्ति तभ्यसत् तमस्तोतारः पूर्व्यं यथा विदरुतस्य गर्भगो हविषा विवर्तन आस्य जानन्तो नाम सिद्धिवक्तन बृहत्ते विष्णो सुमतिं भजामहे इमाधानाघृतस्नुवः हरे इहोपवक्षतः इन्द्रगो सुखदमे रथे एष ब्रह्मा प्रते महे विदथे सगो शिशगो हरी यरुत्तियः प्रते वन्वे मनुषो हर्यतं मदम् इन्द्रो नाम घृतन्नयः हरिभिश्चारुसेजते ऋतो गण आत्वा विशन्तो हरिवर्पसङ्गिरः आचर्षणिप्रावृषभोदनानां राजा गृष्टीनां पुरुहूत इन्द्रः स्तुतश्रवस्यन्नवसोपमदृक् युक्त्वा हरिवृषणायाह्यर्वाङ् प्रयत्सिन्धव प्रसमयदायन् आपः समुद्रगो रथ्येव जग्मुः अतश्चिदिन्द्रः सदसो वरीयान् यदेको सोमः प्रणति दुग्धो अघोषः त्वयामसि त्वेन्द्रियाह्यर्वाङ् अरन्ते सोमस्तनुवे भवाति कृतकृतो मादयः स सुतेषु प्रास्माको अववृतनासु प्रयुत्सु इन्द्राय सोमाः प्रतिवो विदानाः प्रभिर्येभिर्वृषपर्वा विहायाः प्रगम्यमाणान् प्रतिशो गृभाय इन्द्रपिबवृषधोतस्य वृष्णः अहेडमान उपयाहि यज्ञं तुभ्यं भवन्त इन्दवः सुतासः गावो न वज्रेन् स्वमोको अच्छ इन्द्रागहि प्रथमो यज्ञियानां या ते काकुत्सकृता या वरिष्ठा यया शश्वत्पिबसि मध्व ऊर्मिं तया पाहि प्रते अध्वर्यरस्थात् सन्ते वज्रो वर्ततामिन्द्रकव्योः प्रातर्युजा विबोधय अश्विना वेह गच्छतम् अस्य सोमस्य पीतये प्रातर्यावाणा प्रथमागतध्वम् पुरागृध्रादररुषः पिबासः प्रातरिः यज्ञमश्विना ददाते प्रशगो सन्ति कवयः पूर्वभाजः प्रातरिगदध्वमश्विना हिनोत न सायमस्ति देवया अजुष्टम् उतान्यो अस्मद्यजते विचायः पूर्वः पूर्वो गजमानो वनीयान् नक्तं जातास्योषधे रामे कृष्णे असिक्नि च इदघोरजनिरजय किलासं बलितं च यत् किलासं च बलितं च निरितो नाशया पृषत् आनस्वो अश्नुतां वर्णः पराश्वेतानि पातय असितन्ते निलयनम् आस्थानमसितं तव असिक्नियस्योषधे निरितो नाशया पृषत् अस्थिजस्य किलासस्य तनूजस्य च यत्त्वचि कृत्यया कृतस्य ब्रह्मणा लक्ष्मश्वेतमनीनशं सरूपा नाम ते माता सरूपो नाम ते पिता सरूपास्योषधे सा सरूपमिदं कृधि शृणगो भवेम मघवानमिन्द्रम् अस्मिन् भरे नृतमं वाजसातौ शृण्वन्तमुग्रमूतये समत्सु घ्नन्तं वृत्राणि सञ्जितं धनानां धोनुधत्यां पर्वतां दाशुषे वसो निवो वनादिहते यामनोभिया कोपयथ पृथिवीं वृष्णिमादरः युधे यदुग्राः पृषतीरयुग्ध्वं प्रवेपयन्ति पर्वतान् विवञ्जन्ति वनस्पतीन् प्रोवारतमरुतो दुर्मदा इव देवासुः सर्वया विषा पुरुत्रा हि सदृङ्गसे विशो विश्वा अनुप्रभो समच्छुत्वा हवामहे समत्स्वग्निमवसे वाजयन्तो हवामहे वाजेषु चित्रराधसं सङ्गच्छध्वगो संवदध्वं संवो मनागो सुजानतां देवाभागं यथा पूर्वे सञ्जानाना उपासत समानो मन्त्रः समितिः समाने समानं मनः सह चित्रमे समानं मनः सह चित्तमेषां समानं केतो अभिसगोरभध्वं संज्ञानेन वो हविषा यजामः समानीव आकूतिः समाना हृदयानि वः समानमस्तु वो मनः यथा वस्तु सहासुते संज्ञानन्नस्वैः संज्ञानमरणैः संज्ञानमश्विना युवम् इहास्मासु नियच्छतम्। सं ज्ञानं मे बृहस्पतिः सं ज्ञानगो सविता करत् सं ज्ञानमश्विना युवम् इह मह्यन्नियच्छतम् उपच्छायामि वघृणेः अगन्म शर्म ते वयम् अग्ने हिरण्यसन्दृशः अदब्धेभिः सवितः पायुभिष्ट्वं शिवेभिरद्य परिपाहि नो गयम् हिरण्यजिह्वः सुविताय नव्यसे रक्षामाकिर्नो अघसघोष ईषत मदे मदेहि नो ददुः यूथागपामृजुक्रतुः सङ्गृभाय पुरोषता उभया हस्त्यापसो ऋषिः राज आभर क्षिप्रिन्वाजानां पते प्रचेवस्तवदगोसना आतो न इन्द्रभाजया गोश्वश्वेषु शुभ्रुषु सहस्रेषु तु वेमघा यद्देवादेवहेडनं देवासश्च कृमा वयम् आदित्यास्तस्मान्मायूयं ऋतस्यर्तेन मुञ्चत ऋतस्यर्तेन आदित्याः यजत्रा मुञ्चते हमा यज्ञैर्वो यज्ञवाहसः तिष्ठन्तो न शेकिमा मेधस्वता यजमानाः सृजाज्येन जुह्वतः अकामावो विश्वे देवाः शिक्षन्तो नोपशेकिम यदिति वागदिनक्तम् येन येनस्योगरत् भूतं मा तस्मात् भव्यं च द्रुपदादिवमुञ्चतु क्षिप्रिन्वाजानां पते शचेवस्तवदघोषणा आतो न इन्द्रभाजया गोश्वश्वेषु शुभ्रुषो सहस्रेषु तु वेमघा यद्देवादेव हेडनं देवासश्च क्रमा वयम् आदित्यास्तस्मान्मायूयं ऋतस्यर्तेन मुञ्चत ऋतस्यर्तेनादित्याः यदत्र मुञ्चते हमा यज्ञैर्वो यज्ञवाहसः आतिष्ठन्तो न शेकिमा मेधस्सुता आशिक्षन्तो न शेकिमा यजत्रा मुञ्चते हमा यज्ञैर्वो यज्ञवाहसः आशिक्षन्तो न शेकिमा मेधस्वता यजमानाः ऋजाज्येन जुह्वतः अकामावो विश्वे देवाः शिक्षन्तो नोपशेकिम यदिति वा यदि नक्तम् येन येनस्योकरत् भूतं मा तस्मात् भव्यं च द्रुपदादिवमुञ्चतु द्रुपदादिवेन्मुमुचानः स्विन्नस्नात्ते मनादिव भूतं पवित्रेणेवार्ज्यम् विश्वे मुञ्चन्तु मैनसः उद्वयन्तमसस्परे पश्यन्तो ज्योतिरुत्तरं देवं देवत्रा सूर्यम् अगन्मज्योतिरुत्तमम् प्रशासो अघोषपवते हविष्मान् सोमः इन्द्रस्य भागरतयुष्यतायुः समावृषाणं वृषभं कृणोतु प्रियं विशाखो सर्ववीरगो सुवीरम् कस्य वृषासुते स च नियुत्वान् वृषभोरणत् वृत्रः सोमपीतये यस्ते शृङ्गवृषो नपात् प्रणपात् कुण्डपाय्यः यस्मिन् दध्रामनः तगो सध्रीचे रोचयो वृष्णियानि भोगस्यानि नियुतश्चुरिन्द्रम् समुद्रन्न सिन्धव उक्तुषुष्माः उरुव्यच सङ्गिरा विशन्ति इन्द्राय गिरो अनिशितसर्गाः अवः प्रेरयन् सगरस्य बुद्धात् यो अक्षयणेव चक्रिया शुचेभिः विश्वक्तस्तम्भ पृथिवीमुदद्याम् अक्षोदगच्छवसाक्षामबुद्धम् वार्णवातस्तविषेभिरिन्द्रः दृढान्यौ ज्ञादशमान ओजः अवाभिनत्ककुभः पर्वतानाम् आनो अग्ने सुकेतुना इयं विश्वाकपोषसं मार्डीकन्धे हि जीवसे तगोसाममहे भगम् त्वं यो न ऋतायते दक्षं दधासि जीवसे अर्थं युञ्जते मरुतः शुभे सुगं सूरो न मित्रावरुणा गविष्टिषो प्रजागोऽसि चित्रा विचरन्ति तन्यवः दिवः सम्राजा पयसा न उक्षतम् वाचको सुमित्रावरुणा विरावतीम् पर्जन्यश्चित्रां वदति त्विषेमतीम् अभ्रावसतमरुतः सुमायया द्यां वर्षयतमरुणामरेपसम् अयुक्तसप्तशुन्ध्युवः शूरो रथस्य न प्रियः ताभिर्याति स्वयुक्तिभिः बहिष्टेभिर्विहरणयासि तन्तुम् अवव्ययन्नसितं देववत्सः तविद्धतो रश्मयः सूर्यस्य चर्मे वा वाधुस्तमो अप्स्वन्तः पर्जन्याय प्रगायत दिवस्पुत्राय मेढुषे स नो यवसमिच्छतु अच्छावद तव सङ्गीर्भिराभिः अच्छावद तव सङ्गीर्भिराहे स्तुहि पर्जन्यन्नमसाभिवास कनिकृतद्वृषभो धीरदानुः रेतो दधात्वोषधेषु गर्भम् यो गर्भमोषधीनां गवां कृणोत्यर्वतां पर्जन्यः पुरुषीणां तस्मा इदास्ये हविः जुहोता मधुमत्तमम् इडान्नः संयतं करत् तिस्रो यदग्ने शरदस्त्वामित् शुचिं कृतेन शुचयः सपर्यन् नामानि तिद्दधिरे यज्ञानि असोदयन्त तनुवः सुजाताः इन्द्रश्च नः शृणासीरौ इमं यज्ञं मिमिक्षतं गर्भं धत्तग्स्वस्तये ययोरिदं विश्वं भुवनमाविवेश ययोरानन्दो निहितो महश्च शुनासीरावृतभिः संविदानौ इन्द्रवन्तो हविरिदञ्जुषेथाम् आघाये अग्निमिन्धते। स्तृणन्ति बर्हिरानुषक् येषामिन्द्रो युवा सखा अग्न इन्द्रश्च मेदिना अथो वृत्राण्यप्रति युवगो हि वृत्रहन्तमा याभ्यागोऽसु वरदयन्नग्र एव यावातस्थुतुर्भुवनस्य मध्ये प्रदर्शने वृषणावज्रबाहु अग्ने इन्द्रावृत्रहणाहुवेवाम् उतनः प्रिया प्रियासु सप्तस्वसाजुष्टा सरस्वती स्तोम्याभूत् इमा जुह्वाना युष्मदानमोभिः प्रतिस्तोमगो सरस्वति जुषस्व तव शर्मन् प्रियतमे दधानाः। उपस्थेयामशरणन्न वृक्षं त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् तदस्य प्रियमभिबाधो अश्यां नरो यत्र देवयवो मदन्ति परुक्रमस्य सै बन्धुरित्था विष्णोः पदे परमे मध्व उत्सः कृत्वादा अस्तु श्रेष्ठः अद्यत्वा वन्वन्त्सुरेक्णाः मर्त आनाशसु वृत्तिम् इमा ब्रह्म ब्रह्मवाः प्रियात आवरिः सेद वेहिसोरपुरोडाशम् उपनः गिरः शृण्वन्त्वमृतस्य ये सुमृडीका भवन्तु नः अद्यानो देव सवितः प्रजावत्सावी सौभगम् परा दुःस्वप्नियगोऽसु वा विश्वानि देव सवितः दुरितानि परासु वा यद्भद्रं तन्म आसु वा शुचिमर्कैर्बृहस्पतिम् अध्वरेषु नमस्यत अनाम्योज आचके याधारयन्त देवासु दक्षा दक्षपितारा असुर्याय प्रमहसा स इत्क्षेति सुथित ओकसि स्वे तस्मा इडा बिन्वते विश्वदानी तस्मै विषस्वयमेवानमन्ति यस्मिन् ब्रह्मा राजनि पूर्व एते सकोतिमिन्द्र सच्युतिं सच्युतिं जघनच्युतिं कनात् काभान्न आभर प्रयत्स्यन्निव सख्यौ विन इन्द्रमृधोधिः कनेखुन दिवसापयन् अभिनः सुष्ठुतिन्नया प्रजापतिस्त्रियायिषः मुष्कयोर्दधात्सवम् कामस्य तृप्तिमानन्दं तस्याग्ने भाजयेह मा मोदः प्रमोद आनन्दः मुष्कयोर्नीतः ऋत्वेव कामस्य तृप्याणि दक्षिणानां प्रतिगृहे मनसिश्चित्तमाकोतिं वाचः सत्यमशेमहे पशूनागो रूपमन्नस्य यशश्रेष्ठयतां मये यथाहमस्या अतृपग्स्त्रिकै पुमान् यथा स्त्रे तृप्यति पुंसि प्रिये प्रिया एवं भगस्य तृप्याणि यज्ञस्य काम्यः प्रियः ददामीत्यग्निर्वदते तथेति वायुराहतत् अन्ते सत्यं चन्द्रमाः आदित्यः सत्यमोमिति आपस्तत्सत्यमाभरन् यशो यज्ञस्य दक्षिणाम् असौ मे कामः समृद्ध्यताम् नेस्पशमविदन्नन्यमस्मात् वैश्वानरात्पुर एतारमग्नेः अथेमवन्तन्नमृतममूराः वैश्वानरं क्षेत्रजित्याय देवाः एषामिमे पूर्वे अर्मासासन् अयोपासत्मविभृता पुरोणि वैश्वानरत्वया तेनुत्ताः पृथिवीमन्यामभितस्तुर्जनासः पृथिवीं मातरं महीम् अन्तरिक्षमुपब्रुवे बृहते मोदये दिवं विश्वं बिभर्ति पृथिवी अन्तरिक्षं विपप्रथे दुहेद्योर्बृहते पयः न दानशन्ति न तभाति तस्करः नैनः अमित्रो व्यथिरादधर्षति देवागश्चयाभिर्यजते ददाति च योगित्ताभिस्तजते गोपतिः सह न ता अर्वारेणुककाटो अश्नुते न सग्गस्कृतत्रमुपयन्ति ता अभि पुरगायमभयन्तस्य सा तस्य ता अनो गावो मर्त्यस्य वितरन्ति यज्जुनः रात्रि व्यख्यदायते पुरुत्रा देव्यक्षभिः विश्वा अधिश्रियोदिता उपतेगा इवाकरं वृणेषु दुहितर्दिवः रात्रि स्तोमन्न जिज्युषी देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रे शमोर्जन्तुहाना धेनुर्वागस्मानुपसुष्ठुतैतो यद्वाग्वदन्त्य विचेतनानि राष्ट्रे देवानान्निषसादमन्द्रा ततस्त्र ऊर्जन्तुदुहे पयागुंसि क्वस्विदस्याः परमञ्जगाम गौरेमिमागसलिलानि तक्षते एकपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूवुषे सहस्राक्षरावनमे व्योमन् तस्यागो समुद्रा अधिविक्षरन्ति तेन जीवन्ति प्रतिशश्चतस्रः ततः अक्षरत्यक्षरम् तद्विश्वमुपजीवति इन्द्रासूराजनयन् विश्वकर्मा मरुत्वागो अस्तु गणवान् स जातवान् अस्य स्नुषा श्वशुरस्य प्रशिष्टिं सपत्नावातं मनसा उपासताम् इन्द्रः सूरो अतरज्जागोंसि स्नुषा सपत्ना श्वशुरोऽयमस्तु अजगो शत्रून् अयं वादन्तिकितु वाजसातौ अग्नेः क्षत्रवर्धनिभृष्टमोदः सहस्र्यो दीप्यतामप्रयुच्छन् विभ्राजमानः समिधान उग्रः आन्तरिक्षमरुहदगन्द्यां वृषास्य गोंशर्वृषभाय गृह्यसे वृषायमुग्रो नृचक्षसे दिव्यः कर्मण्यो हितो बृहन्नाम वृषभस्य या ककुत्। विषुवान् विष्णु भवतु अयं यो मामको वृषा अथो इन्द्र इव देवेभ्यः बिब्रवीतु जनेभ्यः आयुष्मन्तं वर्चस्वन्तम् अथो अधिपतिं विषाम् अस्याः पृथिव्या अध्यक्षम् इममिन्द्रवृषभं कृणु यः सुशृङ्गस्य वृषभः कल्याणो द्रोण आहितः कार्षेवलप्रगाणेन वृषभेण यजामहे वृषभेण यजमानाः अक्रूरेणेव सर्पिषा मृधश्च सर्वा इन्द्रेण व्रतनाश्च जयामसि यस्यायमृषभो हविः इन्द्राय परिणीयते जयाति शत्रुमायन्तम् अथोऽहं त्रिपुतन्यतः द्रणामः प्रणीरसत् अग्र उद्भिन्दतामसत् इन्द्रशुष्मन्तनुवामेन यस्य नीता विश्वा अभितष्टाभिमातेः ऋषणेह्याबाधं यो नो अस्ति वरुणो लोकं कृणिहि धीरदानो प्रेह्यभिप्रेहि प्रभरा सहस्व तिष्ठषुष्मैः इन्द्रशत्रून् पुरो अस्माकयुध्य अग्ने देतात्पञ्जय शत्रून् सहस ओजसा विशत्रून् विमृधोऽनुदा एतन्ते स्तोमन्तु विजात विप्रः रथन्नदीरस्ववा अतक्षं यदेदग्ने प्रतित्वं देवहर्याः सुवर्वतीरपयेनाजयेम यो घृतेनाभिमानितः इन्द्रचैत्राय जज्ञिषे स नः सङ्कासुपारय प्रधनासाह्येषु च इन्द्रो जिगाय पृथिवीम् अन्तरिक्षगुं सुवर्महत् वृत्रः वरुचेतनः इन्द्रो जिगाय सहसा सहागोंसि इन्द्रो जिगाय प्रतनानि विश्वा इन्द्रो जातो विपुरोरुदाद स नः परस्पावरिवः कृणोतु अयं नरगर्भीतः विश्वजिदुद्भिजित् सोमः ऋषिर्विप्रः काव्येन वायुरग्रे गायज्ञप्रीः साकङ्गन्मनसा यज्ञं शिवो निगुद्भिः शिवाभिः वायो शुक्रो अजामिते मध्वो अग्रन्दिविष्टिषो आयाहि सोमपीतिके स्वारुहो देव नियुत्तुता इममिन्द्रवर्धय क्षत्रियाणाम् अजं विषां विष्पतिरस्तु राजा अस्मा इन्द्रमहिवर्चागोऽसिधेः अवर्चसङ्कृणिहि शत्रुमस्य इममाभजग्रामे अश्वेषु गोषु निरमुम्भजयो मित्रो अस्य प्रश्नं क्षत्रस्य कगुभिष्टिगस्व ऋतो न उग्रो विभजा वसूनि अस्मे द्यावा पृथिवी भूरि वामं सन्दुहातां घर्मधुके वधेनुः अयगो राजा प्रिय इन्द्रस्य भूयात् प्रियोगवामोषधीनामुदापां युनज्मित उत्तरावन्तमिन्द्रम् येन जयासि न पराजयासि तत्त्वाकरेकवृषभग्स्वानाम् अथो राजन्नुत्तमं मानवानाम् उत्तरस्तु मधुरेते सपत्नाः एकवृषा इन्द्रसखा जिगीवान् विश्वा आशाः पृतनाः सञ्जयन्ति यन् अभितिष्ठशत्रो यतः सहस्व तुभ्यं भरन्ति क्षितयो यविष्ठ बलिमग्ने अन्तित ओत दूरात् आबन्धुष्टस्य सुमतिं च गिद्धि बृहत्ते अग्ने महिषर्म भद्रम् यो देह्यो अनमयद्वधस्मैः यो अर्यपत्नीरुषश्चकार स निरुध्यानहुषो यह्वो अग्निः विषश्चक्रे बलिहृतः सहोभिः प्रसद्यो अग्निः अत्येष्यन्यान् आविर्यस्मै दारुतलो बभूत ईडेन्यो बभूव ईडेन्यो वपुष्यो विभावा प्रियोभिषामतिथिर्मानुषीणां ब्रह्मज्येष्ठा वीर्या सम्भृतानि ब्रह्माग्रे ज्येष्ठं दिवमाददान ऋतस्य ब्रह्म प्रथमोत जज्ञे तेनार्हति ब्रह्मणा स्पर्धितुं कः ब्रह्मस्य च कृतवतेः ब्रह्मणा सरवामिताः ब्रह्मयज्ञस्य तन्तवः ऋत्विजो येह विष्कृतः शृङ्गाणि वेच्छृङ्गिणागो सन्ददृशिरे दशालवन्तः स्वरवः पृथिव्यां ते देवासस्वरवस्तस्थिवागोंसः नमः सखिभ्यः सन्नान्मावगात अभिभूरग्निरतरद्रजागोंसि स्पृथो विहत्य पृतना अभिश्रेः जुषाणो माहुतिं मामहिष्ट हत्वा सपत्नानवरिवस्करन्नः ईशानं त्वा भुवनानामभिश्रियम् स्तौम्यग्नौ रुकृतगो सुवीरम् हविर्जुषाणः सपत्नागो अभिभूरसि रहि शत्रुगोरवमृथो नुदस्व सप्रत्नवन्नवीयसा अग्ने द्युम्नेन संयता बृहत्तन्थभानुना नवन्नुस्तममग्नये दिवश्येनागजेजनं वसोः कुविद्वनादिनः। स्वारुहायस्य श्रियो दृशे रैर्वीरवतो यथा अग्रे यज्ञस्य तन्तवः अदाभ्यः पुर एता अग्निर्विषां मानुषीणां तोर्णे रथः स दानवः नमगो सोमाय वाजिने आद्यं पयसोदने जुष्टको शुचितमम्बसो नमगो सोमजुषस्वनः पीयूषस्येह तृप्णिः तस्ते भागऋता वयम् नवस्य सोमते वयम् आसमतिं वृणेमहे स नो रास्व सहस्रिणः नवगो हविर्जुषस्वनः ऋतुभिः सोमभूतमं तदङ्गप्रतिहर्यिणः राजन् सोमस्तुस्तये नवग्रस्तमन्नवगो हविः इन्द्राग्निभ्यान्निवेदय तज्जुषेधागो सचेतसा शुचिन्नस्तमन्नवजातमद्य इन्द्राग्ने वृत्रहणा जुषेधाम् उभाविभागो सह वाजो हवीमि तावाजगो सद्य उषतेधेष्ठा अग्निरिन्द्रो नवस्य नः अस्य हव्यस्य तृप्यताम् इह देवौ सहस्रिणौ यज्ञन्न आहे गच्छताम् वसवन्तगो सुवर्विदम् अस्य हव्यस्य तृप्यताम् अग्निरिन्द्रो नवस्य नः विश्वान् देवागस्तर्पयत हविषोऽस्य नवस्य नः सुवर्विदो हि जज्ञिरे एदं वरे सुष्टरे मानवेन अयं यज्ञो यजमानस्य भागः अयं बभूव भुवनस्य गर्भः विश्वे देवा इदमद्यागमिष्टाः इमे नुद्या वा पृथिवी समीची तन्वाने यज्ञं पुरुपेषु सन्धिया आस्मै प्रणीतां भुवनानि विश्वा प्रजां पुष्टिममृतन्नवेन इमे धेनो अमृतं ये दुहाते वयस्वत्युत्तरामेतु पुष्टिः इमै यज्ञं जुषमाणेन वेन समीचीद्या वा पृथिवी घृताची यविष्टो हव्यवाहनः चित्रभानुर्घृतासुतिः नवजातो विरोचसे अग्ने दत्ते महित्वनं त्वमग्ने देवताभ्यः भागे देव नमीयसे स एना विद्वान् यक्षसे नवग्रस्तोमञ्जुषस्वनः अग्निः प्रथमः प्राश्नातो स हि वेदि यथा हविः शिवा अस्मभ्यमोषधीः कृणोतु विश्वदर्शनिः भद्रान्न श्रेयः समनिष्ट देवाः त्वया वसेन समसेमहि त्वा स नो मयो भोः पितो आविशस्व वृन्तो गायतनुवे स्योनः एतमुत्यं मधुना संयतं यवम् सरस्वत्या अधिमनावतिर्कृशुः इन्द्र आसीच्छेरपतिश्रितक्रतुः कीनाडा आसन् मरुदस्य दानवः। हरिः ओम्।